शरीरं सुरूपं तथा वा कलदत्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चेन्नलदत्नं गुरोरङ्घ्रिपत्मे ततः किं ततः किं ततः किं ततः किं कलदत्रं धनं पुत्रपौत्रादि सर्वं गृहम बांधवा सर्वमे तथि जातम गुरोरं धृपत्मे ततः किम ततः किम ततः किम ततः किम, किम, किम।, किम। शडंगा दिवेदो मुखे शास्त्रविद्या विद्या कवित्वादि गद्यम सुपद्यम करोति मनश्चेन्न लग्नं गुरोरन्ध्रिपत्मे तत् किं तत् किं तत् किं तत् किं विदेशेषु मान्य स्वदेशेषु धन्य सदाचारवृत्तेषु मत्तो न चान्य मनश्चेन्न लग्नं गुरोरन्ध्रिपत्मे

न भोगे न योगे न वाजिराजौ न कान्तामुखेनैव वित्तेषु चित्तम् मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् अरण्ये किम, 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 किम। न वा स्वस्य गेहे न कार्ये न देहे मनोवर्तते दे मे त्वनर्घ्ये मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे तत किं तत् किं तत् किं तत् किं गुरोरष्टतं यः पठेत् पुण्यदेहि यदुर्भूपदुर्ब्रह्मचारी च चा देहि लभे दवांछिता पदम ब्रह्म सत्यम गुरो वाक्य मनो य <laughs>